ॐ श्री महागणपतये नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। ॐ अथ विष्णुसूक्तम्। विष्णोर्नुकौ वीर्याणि प्रवो जय्यः पार्थिवानि विममे रजांसि। यो अस्कभायदुत्तरं सधस्थं विचक्रमाणस्त्रेदुरुगायः। प्रतद्विष्णुस्तवते वीर्येण मृगोन्न भीमकुचरो गिरिष्ठाः। यस्योरुषु त्रिषु विक्रमाणेष्वधिक्षियन्ति भुवनानि विश्वा। प्रविष्णवे शूषमेतु मन्मगिरिक्षित उर्गायाय विष्णे। य इदं दीर्घं प्रयतं सतस्तमेको विममे त्रिभिरित्पदेभिः। यस्य त्रिपूर्णा मधुना पदान्यक्षीयमाना स्वधया मदन्ति। य ऊत्रिधातु पृथिवी मुतद्यामेको दातार भुवनानि विश्वा। तदस्य प्रियमभिपातो अस्यान्नरो यत्र देवयवो मदन्ति। उरुक्रमस्य स हि बन्धुरित्था विष्णोः पदे परमे मध्व उत्सः। तावां वास्तून्युष्मसीगमध्यै यत्र गावो भूरिशृङ्गा अयासः। अत्रागतदुरुगायस्य विष्णोः परमं पदमवभाति भूरि। प्रवः पान्तमन्दसो धिया यते महेशूराय विष्णवे चार्चत। यासानूनि पर्वतानामदाभ्यामकस्तस्तुरर्वतेव साधुना। त्वेषमित्था समरणं शिमीवतोरिन्द्राविष्णु सुतपावामरुष्यति। यामत्याय प्रतिधीयमानमित्कृशा नोरस्तुरसनामुरुष्यतः। ता वर्धयन्ति मह्यस्य पौंस्यन्न मातरा आनयति रेतसे भुजे। दधाति पुत्रो वरं परं पितुर्नाम तृतीयमधिरो चने दिवः। तत्तदिदस्य पौंस्यं कृणीम सीनस्य त्रादुरवृकस्य मिल्हुषः। यः पार्थिवानि त्रिभिरित्विगामभिरुरुक्रमिष्टोरुगायाय जीवसे। द्वे इदस्य क्रमणे स्वदृशो विख्यायमर्त्यो भुरण्यति। तृतीयमस्य न क्षीराददशति वयश्च न पातयन्तः पतत्रिणः। चतुर्भिः साकन्नवतिञ्च नामभिश्चक्रन्न वृत्तौ व्यतीङ्ग्रविविपत्। बृहच्चरीरो विमिमानऋक्वभिर्युवा कुमारः प्रत्येत्या हवम्। भवामित्रो न शेषो घृतासुतिर्विभूतत्युम्न एवया सप्रताः। अधा ते विष्णो विदुषा चिदध्यस्तोमो यज्ञश्चराद्यो हविष्मथा। यः पूर्व्याय वेदसे नवीयसे सुमज्जानहे विष्णवे तदाशति। यो जातमस्य महतो महीब्रवत् सेदुश्रवो भिर्युज्यन् चिदभ्यसत्। तमुस्तोतारपूर्व्यं विदऋतस्य गर्भं जनुषापि पर्तन। आस्य जानन्तो नाम चिद्विचक्तन महस्ते विष्णो सुमतिं भजामहे। तमस्य राजा वरुणस्तमश्विना क्रतुं सचन्तमारुतस्य वेधसः। धातारदक्षमुत्तमम हविधौ व्रजं च विष्णुः अपूर्णुते। आयो विवाय सचताय दिव्य इन्द्राय विष्णुः सुकृतरः। वेदा अजिन्वत्रिष दस्त आर्यमृतस्य भागे यजमान मा भजत्। स वां कर्मणा समीशाहीनो वीन्द्रा विष्णु अपसस्पारे अस्य। जुषेथायज्ञन्द्रवीणञ्च दत्तमरिष्टैर्नः पथिभिः पारयन्त। या विश्वात्साञ्जनितारः मतीनामिन्द्रा विष्णु कलशा सोमधना। प्रवाङ्गिरशस्यमाना अवन्तु प्रस्तोमासो गीयमानासो अर्कैः। इन्द्रा विष्णु मथपतिमता नामा सोमय्या तन्द्रविनो ददाना। संवामञ्जन्वक्तुभिर्मतीनां संस्तोमासशस्यमानास उक्तैः। आवामश्वासो अभिमतिप्शाक इन्द्रा विष्णुः दमादो वहन्तु। जुषेतां विश्वहवनामतीनामुप ब्रह्माणि शृणुतं गिरो मे। इन्द्रा विष्णु तत्पनयायौ वां सोमस्य पद उरुचक्रमाथे। अकृणुतमन्तरिक्षं वरीयो प्रततं जीवसे नो रजांसि। इन्द्र आविष्णु हविषा आवावृधानाग्र आद्वा नानमसारादहव्यां घृता आसुति द्रविनन्दत् मस्मे समुद्रस्थः कलशः सोम दानः। इन्द्र आविष्णु पिबतं मध्वो अस्य सोमस्य दस्रा जठरं पृणेथाम्। आवामन्दांसि मदिराण्यग्मनुप ब्रह्माणि शृणुतं हवं मे। उभाजिज्ञतुर्न पराजयेतेन पराजिज्ञकतरश्च नैनौ। इन्द्रश्च विष्णो यदपस्पृधेतान् त्रेधा सहस्रं वितदैरयेताम्। परो मात्रया तन्वा आवृधान न ते महित्वमन्वश्नुवन्ति। उभे ते विद्मरजसि पृथिव्या विष्णो देवत्वं परमस्य वित्से। न ते विष्णो जायमानो न जातो देव महीं नः परमन्दमाप। उतस्तब्ना नाकपृष्वं बृहन्तन् दातर्थप्राचीं ककुभं पृथिव्याः। इरावती धेनुमतिः भूतं सूय वसिनि मनुषे ततस्ये। व्यस्तब्ना रोदसी विष्णा वेते दाधथ पृथिवीमभितो मयूखैः। उर्यज्ञाय चक्रतुरु लोकञ्जनयन्ता सूर्यमुषासमग्निं। दासस्य चिद्वृषशिप्रस्य माया जघ्नुर्तुर्नरा पृतनाज्येषु। इन्द्र आविष्णो हिता शम्बरस्य नवपुरो नवतिञ्च तिष्ठं। शतं वच्चिन सहस्रं च साकं हतो अप्रत्यसुरस्य वीरान्। इयं मनीषा बृहति बृहन्तोरुक्रमा तवसा आवर्धयन्ति। ररेवांस्तो मं विधते एषु विष्णो पिन्व तमिषो वृजनेष्विन्द्र। वशत्ते विष्णवास आकृणोमि तन्मे जुषस्वसिपि विष्टहव्यं। वर्धन्तु त्वा सुष्ठुतयो गिरो मे यूयं पास्ल स्वस्तिभिः सदा नः। नो मूर्तो दयते स निष्यन्यो विष्णव उर्गाय दाशत्। प्रयस्त्रा च मनसा यजातयेतान्वन्तन्नर्य मा विवासात्। त्वं विष्णो सुमतिं विश्वजन् याय प्रयुतमेव यावो मदिन्दाः। पर्चो यदा न सुवितस्य भूरि। रश्वा आवत पुरुचन्द्रस्य रायः। त्रिर्देव पृथिवीमेष एतां विचक्रमेषद सम्महित्वा प्रविष्णुरस्तु तव सस्तवीयान् त्वेषं ह्यस्य स्थविरस्य नाम विचक्रमे पृथिवीमेष एतां क्षेत्राय विष्णुर्मनुष्ये तदस्यन् ध्रुवासो अस्य कीरयोजना आस उरुक्षेतिं जुषनिमाचकार प्रतत्ते अत्यसिपिविष्टनामार्यशंसामि वयुर्नानि विद्वान् तन्त्वा गृह्णामि तव समतौ याक्षयन्त मस्य रजसः पराके किमिते विष्णो परिचक्ष्यं भूत्य यत्त्ववक्ष्यसि पिविष्टो अस्मि मावर्पो अस्मदपगूह एतत् यथन्यरूपसमिते बभूथ वशते विष्णवास आकृणोमि तन्मे जुषस्व सिपिविष्टहव्यं वर्धन्तु त्वा सुष्ठुतयो गिरो मे यूयं पातस्वेस्तिभिः सदा नः। इति विष्णुसूक्तं सम्पूर्णम्।